इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः अयम् संजय दत्त सतीही। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य समुदीरयत् यत् I2U2 इति भारत इज़राइल संयुक्तारब अमीरात संयुक्तराज्य अमेरिका देशानां समूहस्य कार्यप्रणाल्यान्तर्गतं एतानि राष्ट्राणि जलोर्जा पर्यावरण स्वास्थ्य अन्तरिक्ष निवेशाय कार्यं कुर्वन्ति इति। राष्ट्रव्यापि सूच्यौषधाभियानान्तर्गतं साम्प्रतं यावत् देशे 99.1% कोट्यधिकानि कोरोना रोधि सूच्यौषधानि वितरितानि। श्रीलंकायाः सभाध्यक्षः महिन्द्रा अभयवर्धने अवदत् यत् सः अद्यावधि राष्ट्रपतेः गोटेबाया राजपक्षे वर्यस्य त्यागपत्रं न प्राप्तवान्। उपराष्ट्रपतिः एम वेंकैया नायडुः देशे थैलेसीमिया सिकल सेल रक्तहीनता सदृशानां आनुवांशिक रोगाणां दूरीकरणाय तन्निवारणाय च उपायानां अन्वेषण विषयस्य प्रत्यपादनं करोति। अपि च क्रीडा वार्तायां भारत इंग्लैंड दलयोर्मध्ये क्रीड्यमानायाः एकदिवसीय क्रिकेट स्पर्धा श्रृंखलायाः द्वितीया स्पर्धा प्रचाल्यमाना वर्तते। भारतं पणकं विजित्य क्षेत्ररक्षणं कुरुते। साम्प्रतं यावत् एकस्य क्रीडकस्य हानौ इंग्लैंड दलं 140 धावनांकानि समधिगतवत् इति। अपि च प्रियाः श्रोतारः, कोविड कोरोना महामारी संकटम् इदानीमपि न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् अस्माभिः साकम् उपायत्रयं स्वीकुर्वन्तु। सामाजिक दौर्यं परिपालयन्तु, पाणिपादञ्च यथासमयम् अवधारयन्तु, दैहिक दूरतां पालयन्तु, यतोहि औषधमपि समवधानता अपि। अधुना वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य समुदीरयत् यत् I2U2 इति भारत इज़राइल संयुक्तारब अमीरात संयुक्तराज्य अमेरिका देशानां समूहस्य कार्यप्रणाल्यान्तर्गतं एतानि राष्ट्राणि जलोर्जा पर्यावरण स्वास्थ्य अन्तरिक्ष क्षेत्रेषु निवेशवर्धनाय कार्यं कुर्वन्ति। प्रधानमन्त्री मोदी अवोचत् यत् I2U2 इति भारत इज़राइल संयुक्तारब अमीरात संयुक्तराज्य अमेरिका देशानां अस्मिन् प्रथमे एव शिखर सम्मेलने एका सकारात्मक कार्यप्रणाली विनिर्धारिता अस्ति। अपि च राष्ट्राणां सम्भूय कौशलबलेन मानवतायाः समृद्ध्यै एकस्मिन् मञ्चे आगन्तुं शक्यते। अवधेयास्पदं वर्तते यत् आभासीय माध्यमेन एतत् शिखरोपवेशनं सम्बोधयन् प्रधानमन्त्री मोदी अवोचत् यत् असौ खाद्य सुरक्षां सुनिश्चेतुं विश्वस्तरीय विकासस्य प्रयासम् अग्रेवर्धनाय एतद्दिशि कार्यं करिष्यति। सः उक्तवान् यत् नैकेषु क्षेत्रेषु संयुक्त परियोजनाः अभिज्ञाताः अथ च एतद्दिशि कार्यवर्धनाय कार्ययोजना निर्मिता अस्ति। श्रीमोदी विश्वसिति यत् अयं भारत इज़राइल संयुक्तारब अमीरात संयुक्तराज्य अमेरिकीयः समूहः वैश्विकस्तरे ऊर्जा सुरक्षा खाद्य सुरक्षा आर्थिक विकास दिशि च महत्वपूर्ण योगदानं करिष्यति इति। राष्ट्रव्यापि सूच्यौषधाभियानान्तर्गतं साम्प्रतिकं यावत् देशे 99.1% कोट्यधिकानि कोरोना रोधि सूच्यौषधानि वितरितानि सन्ति। अस्मिन् अवधौ देशे 39.1% संख्याकानि नूतन प्रकरणानि पञ्जीकृतानि। देशे परिष्कारमिति प्रतिशतम् 98.49 अस्ति। अखिलेपि देशे साम्प्रतं यावत् 1,86,00,000 कोरोना परीक्षणानि समनुष्ठितानि सन्ति। अवधेयास्पदं वर्तते यत् श्वः आरभ्य शासकीय केन्द्रेषु वयसा 18 ऊनषष्टि वयोवर्तिभ्यः जनेभ्यः कोविड रोधि सूच्यौषधस्य अतोऽपि प्रभाविपरं सूच्यौषधं निःशुल्कं प्रदास्यते इति। केन्द्रीय मन्त्री अनुराग सिंह ठाकुरः अवोचत् यत् स्वतन्त्रतायाः 75 वर्षपूर्त्यवसरे स्वतन्त्रतायाः अमृत महोत्सवकाले आगामि 75 दिवसेष् एतत् सूच्यौषधं प्रदास्यते इति। प्रियाः श्रोतारः, संस्कृतवार्तायाः प्रसारणमिदं आकाशवाण्याः प्रसार्यते। भवन्तः www.newsonair.com इत्यत्र अथ च newsonair इति चलदूरभाषीय तन्त्रांशे अपि एतद् वार्ता संस्करणं श्रोतुं शक्नुवन्ति।
श्रीलंकायाः सभाध्यक्षः महिन्द्रा अभयवर्धने अवदत् यत् सः अद्यावधि राष्ट्रपतेः गोटेबाया राजपक्षे वर्यस्य त्यागपत्रं न प्राप्तवान्। अस्मिन् अवसरे श्रोतोभिः अवगतं यत् राष्ट्रपतिः गोटेबाया राजपक्षे स्वगन्तव्यस्थानं यावद् नैव प्राप्तवान् इत्यतः त्यागपत्रं तेन न प्रेषितम् इति प्रतिभाति। स्थानीय वार्ताभिकरणानुसारम् अद्य त्यागपत्रस्य प्राप्तिः भवेत्। ह्यस्तन संघर्षे चतुरशीति जनाः व्रणिताः आसन्। कोलम्बो राष्ट्रिय चिकित्सालये तेषाम् उपचारः जायमानः अस्ति। चिकित्सालयतः ज्ञातं यत् संसद भवनस्य पार्श्वे जाते संघर्षे द्विचत्वारिंशत् जनान् चिकित्सालयं प्रति आनीतवन्तः। प्रधानमन्त्री रानिल विक्रमसिंघे प्रदर्शनकारिभ्यः स्वकार्यालय रक्षायै व्यवस्थापालनाय च आवश्यक उपायाञ्च कर्तुं सैन्यबलं समादिशत् इति। ब्रिटेन देशीयः पूर्व वित्तमन्त्री ऋषि सुनकः आगामि कंजरवेटिव दलीयः नेता प्रधानमन्त्रिरूपेण च चयनाय सांसदानां प्रथम चरणात्मकं मतदानं विजितवान् इति। असौ अष्टाशीति संख्याकानां टौरी दलीय सांसदानां मताधिकारम् अधिगतवान्। व्यापारमन्त्री पेनी मार्डोण्ट 67, विदेश सचिवः लिन्ज ट्रस च 50 मतानि अधिगतवान्। अनेन सहैव प्रधानमन्त्री पद प्रत्याशित्वेन 6 जनाः अवशिष्टाः विद्यन्ते। वित्तमन्त्री नादिम जहावी, पूर्व विदेशमन्त्री जेरेमी हंट एतौ द्वौ एतस्मात् बहिर्भूतौ। अवधेयास्पदं वर्तते यत् ऋषि सुनकः कंजरवेटिव दलस्य 58-300 संख्याकेष् संसद सदस्येष् 88 सदस्यानां मतम् अधिगतवान् इति। भारत इंग्लैण्ड दलयोर्मध्ये क्रीड्यमाणायाः एकदिवसीय क्रिकेट स्पर्धा श्रृंखलायाः द्वितीया स्पर्धा साम्प्रतं प्रचाल्यमाना वर्तते। भारतं पणकं विजित्य क्षेत्ररक्षणं कुरुते। इंग्लैण्ड दलं प्रथमं क्रीडत् एकस्य क्रीडकस्य हानिपुरस्सरं 50 धावनांकानि समधिगतवत्। भारतीय पक्षतः हार्दिक पंड्या एकं क्रीडकं क्रीडातो बहिष्कृतवान्। अवधेयास्पदं वर्तते यत् भारतं अस्यां स्पर्धायां एकेन अंकेन अग्रत्वं भजते। प्रथमायां स्पर्धायां भारतं 10 क्रीडकानां सुरक्षापूर्वकं इंग्लैण्ड दलं पराजयत् अस्ति। इतः प्राक् भारतं निकषस्पर्धायां समत्वम् अभजत, अपि च 20-20 स्पर्धामालिकाम् एकं विरुध्य अंकद्वयेन विजितवान् इति। दक्षिण कोरियायाम् आयोजितायाम् अन्ताराष्ट्रिय लक्ष्यभेद संघस्य लक्ष्यभेद विश्व चषक स्पर्धा श्रृंखलायाम् अद्य भारतं पदकतालिकायां शीर्षस्थाने अस्ति। भारतेन त्रिभिः स्वर्ण पदकैः साकं चतुर्भिः रजक पदकैः एकेन कांस्य पदकेन सह आहत्य 8 पदकानि विजित्य स्पर्धा समाप्ति कृता। पुरुषाणां 10-मीटर मितायाम् एयर राइफल इति स्पर्धायाम् अर्जुन बबूता साहू, तुषार माने, पार्थ मखीजानां भारतीय दलेन दक्षिण कोरिया दलं पराजित्य स्वर्ण पदकं प्राप्तम्। 10-मीटर मितायाम् एयर राइफल इत्यस्यां दलस्पर्धायां रमिता एलावेनिल वलारिवन मेहुली घोषानां दलेन रजत पदकं प्राप्तम्। एयर पिस्टल एतस्यां दलक्रीडायां भारतीय पुरुष महिला दलाभ्यां रजक पदकौ प्राप्तौ। वार्तायाः अन्ते मुख्य वार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्रमोदी अद्य समुदीरयत् यत् I2U2 इति भारत इज़राइल संयुक्तारब अमीरात संयुक्तराज्य अमेरिका देशानां समूहस्य कार्यप्रणाल्याम् एतानि राष्ट्राणि जलोर्जा पर्यावरण स्वास्थ्य अन्तरिक्ष क्षेत्रेष् निवेशवर्धनाय कार्यं कुर्वन्ति। राष्ट्रव्यापि सूच्यौषधाभियानान्तर्गतं साम्प्रतं यावत् देशे 99-100 कोट्यधिकानि कोरोनारोधि सूच्यौषधानि वितरितानि। अपि च क्रीडावार्तायां भारत इंग्लैण्ड दलयोर्मध्ये द्वितीया एकदिवसीय क्रीडा साम्प्रतं प्रचलति इति वार्ताः।